ओम श्री परमात्मने नमः। श्रीमद्भागवत महात्म्य अथ षष्ठो अध्यायः। कुमारावुचुः अथ तेषां प्रवक्ष्यामः सप्ताह श्रवणे विधिं सहायैर्वशुभिश्चैव प्रायः साध्यो विधिः स्मृतः। देवज्ञं तु समाहूय मुहूर्तं पृच्छय यत्नतः विवाहेयादृशं वित्तं तादृशं परिकल्पयेत्। नभस्य आश्विनोर्चौचौ मार्गशीर्षः शुचिर्नभाः एते मासाः कथारम्भे श्रोतॄणां मोक्षसूचकाः। मासानां विप्रहेयानि तानि त्याज्यानि सर्वथा सहायाश्चेतरे तत्र कर्तव्याः सोद्यमाश्च ये। देशे देशे तथा शेयं वार्ता प्रेष्या प्रयत्नतः भविष्यति कथा चात्र आगन्तव्यं कुटुम्बिभिः। दूरे हरिकथाः केचित् दूरे चाच्युतकीर्तनाः स्त्रियः शूद्रादयो ये च तेषां बोधो यतो भवेत्। देशे देशे विरक्ता ये वैष्णवाः कीर्तनोत्सुकाः तेष्वेव पत्रं प्रेष्यं च तल्लेखनमितीरितं। शतां समाजो भविता सप्तरात्रं सुदुर्लभः अपूर्वरसरूपैव कथा चात्र भविष्यति। श्रीभागवत पीयूषपानाय रसलम्पटाः भवन्तश्च तथा शीघ्र मायात प्रेम तत्पराः। नावकाशः कदाचिच्चेद्दिनमात्रं तथापि तु सर्वथा गमनं कार्यं क्षणोत्रैव सुदुर्लभः। एवमाकारणं तेषां कर्तव्यं विनयेन च आगन्तुकानां सर्वेषां वासस्थानानि कल्पयेत्। तीर्थे वापि वने वापि गृहे वा श्रवणं मतं विशाला वसुधा यत्र कर्तव्यं तत् कथास्थलं। शोधनं मार्जनं भूमेर्लेपनं धातुमण्डनं गृहोपस्करमुद्धृत्य गृहकोणे निवेशयेत्। अर्वाकपञ्चाहतो यत्नादास्तीर्णानि प्रमेलयेत्। कर्तव्यो मण्डपः प्रोच्चैः कदलीखण्डमण्डितः फलपुष्पदलैर्विश्वगवितानेन विराजितः। चतुर्दिक्षु ध्वजारोपौ बहुसम्पद्विराजितः। ऊर्ध्वं सप्तैव लोकाश्च कल्पनीयाः सविस्तरं तेषु विप्रा विरक्ताश्च स्थापनीयाः प्रबोध्य च। पूर्वं तेषामासनानि कर्तव्यानि यथोत्तरं वक्तुश्चापि तथा दिव्यमासनं परिकल्पयेत्। उदङ्मुखो भवेद् वक्ता श्रोता वै प्राङ्मुखस्तदा प्राङ्मुखश्चेद् भवेद् वक्ता श्रोता चोदङ्मुखस्तदा। अथवा पूर्वदिग्गेया पूज्यपूजकमध्यतः श्रोतॄणामागमे प्रोक्ता देशकालादिको विधेः। विरक्तो वैष्णवो विप्रो वेदशास्त्रविशुद्धिकृतौ दृष्टान्तकुशलो धीरो वक्ता कार्योऽति निःस्पृहः। अनेकधर्मविभ्रान्ताः स्त्रैणाः पाखण्डवादिनः शुकशास्त्रकथोच्चारे त्याज्यास्ते यतिपण्डिताः। वक्तुः पार्श्वे सहायार्थमन्यः स्थाप्यस्तथाविधः पण्डितः संशयच्छेत्तालोकबोधनतत्परः। वक्ताक्षरं प्रकर्तव्यं दीनादरवागवृताप्तये। अरुणोदयेशो निर्वर्त्य शौचं स्नानं समाचरेत्। नित्यं संक्षेपतः कृत्वा सन्ध्याद्यं स्वं प्रयत्नतः कथाविघ्नविघाताय गणनाथं प्रपूजयेत्। पितॄन् सन्तर्प्य शुद्ध्यर्थं प्रायश्चित्तं समाचरेत्। मण्डलं च प्रकर्तव्यं तत्र स्थाप्यो हरिस्तथा कृष्णमुद्दिश्य मन्त्रेण चरेत् पूजाविधिं क्रमात्। प्रदक्षिणनमस्कारान् पूजान्ते स्तुतिमाचरेत्। संसारसागरे मग्नं दीनं मां करुणानिधे कर्ममोहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवतस्यापि ततः पूजा प्रयत्नतः कर्तव्या विधिना प्रीत्या धूपदीपसमन्विता। ततस्तु श्रीफलं धृत्वा नमस्कारं समाचरेत्। स्तुतिः प्रसन्नचित्तेन कर्तव्या केवलं तदा। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। मनोरथो मदीयोऽयं सफलः सर्वथा त्वया
निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशवौ। एवं दीनवचः प्रोच्य वक्तारं चाथ पूजयेत्। शम्भूष्य वस्त्रभूषाभिः पूजान्ते तं च संस्तवेत्। शुकरूपप्रबोधज्ञौ सर्वशास्त्रविशारदौ। एतत् कथाप्रकाशेन मदज्ञानं विनाशयौ। तदग्रे नियमः पश्चात् कर्तव्यः श्रेयसे मुदा। सप्तरात्रं यथाशक्त्या धारणीयः स एव हि। वर्णं पञ्चविप्राणां कथाभङ्गनिवृत्तये। कर्तव्यं तैर्हरेर्जाप्यं द्वादशाक्षरविद्यया। ब्राह्मणान् वैष्णवांश्चान्यास्तथा कीर्तनकारिणः नत्वा सम्पूज्य दत्ताज्ञः स्वयमासनमाविशेत्। लोकवित्तधनागारो पुत्रचिन्तां व्युदश्य च कथाचित्तः शुद्धमतिः शलभेत फलमुत्तमम्। आशूर्योदयमारभ्य सार्धत्रिप्रहरान्तकं वाचनीया कथा सम्यक् धीरकण्ठं सुधीमता। कथाविरामः कर्तव्यो मध्याह्ने घटिकाद्वयं। तत्कथामनुकार्यं वै कीर्तनं वैष्णवैस्तदा। मलमूत्रजयार्थं हि लघ्वाहारः सुखावहः। हविष्यानेन कर्तव्यो ह्यैकवारं कथार्थिना। उपोष्य सप्तरात्रं वै शक्तिश्चेत् शृणुयात् तदा। घृतपानं पयःपानं कृत्वा वै शृणुयात् सुखम्। फलाहारेण वा भाप्यमेकभुक्तेन वा पुनः। सुखसाध्यं भवेद्यस्तु कर्तव्यं श्रवणाय ततौ। भोजनं तु वरं मन्ये कथाश्रवणकारकम्। नोपवासो वरः प्रोक्तः कथाविघ्नकरो यदि। सप्ताहव्रतिनां पुंसां नियमान् शृणु नारदौ। विष्णुदीक्षाविहीनानां नाधिकारः कथाश्रवे। ब्रह्मचर्यमधः सुप्तिः पत्रावल्यां च भोजनं। कथासमाप्तौ भुक्तिं च कुर्यात् नित्यं कथाव्रती। द्विदलं मधुतैलं च गरिष्ठानं तथैव च। भावतुष्टं पर्युषितं जह्यात् नित्यं कथाव्रती। कामं क्रोधं मदं मानं मत्सरं लोभमेव च। दम्भं मोहं तथा द्वेषं दूरयेत् च कथाव्रती। वेदवैष्णवविप्राणां गुरुगोव्रतीनां तथा। स्त्रीराजमहतां निन्दां वर्जयेद्यः कथाव्रती। रजस्वलान् त्यज म्लेच्छपतितभ्रात्यकैस्तथा। द्विजद्विडवेदबाह्यैश्च न वदेद्यः कथाव्रती। सत्यं शौचं दयां मौनमार्जवं विनयं तथा। उदारमानसं तद्वदेवं कुर्यात् कथाव्रती। दरिद्रस्य क्षयरोगी निर्भाग्यः पापकर्मवान्। अनपत्यो मोक्षकामः शृणुयाच्च कथामिमाम्। अपुष्पाकाकवन्ध्या च वन्ध्याया च मृतार्भका। स्रवद्गर्भा च या नारी तया श्राव्या प्रयत्नतः। एतेषु विधिना श्रावे तदक्षयतरं भवेत्। अत्युत्तमा कथा दिव्या कोटियज्ञफलप्रदा। एवं कृत्वा व्रतविधिमुद्यापनमथाचरेत्। जन्माष्टमी व्रतमिव कर्तव्यं फलकाङ्क्षिभिः। अकिञ्चनेषु भक्तेषु प्रायो नोद्यापनाग्रहः। श्रवणेनैव पूतास्ते निष्कामा वैष्णवा यतः। एवं नगाः यज्ञेऽस्मिन् समाप्ते श्रोतृभिस्तदा। पुस्तकस्य च वक्तुश्च पूजाकार्यातिभक्तितः। प्रसादतुलसीमाला श्रोतृभ्यश्चाथ दीयताम्। मृदङ्गताललितं कर्तव्यं कीर्तनं ततः। जयशब्दं नमः शब्दं शङ्खशब्दं च कारयेत्। विप्रेभ्यो याचकेभ्यश्च वित्तमन्नं च दीयताम्। विरक्तश्चेद् भवेत् श्रोता गीतावाच्या परेहनि। गृहस्थश्चेत्तदा होमः कर्तव्यः कर्मशान्तये। प्रतिश्लोकं तु जुहुयाद् विधिना दशमस्य च। पायसं मधुसर्पिश्च तिलान्नादिकसंयुतम्। अथवा हवनं कुर्यात् गायत्र्या सुसमाहितः। तन्मयत्वात् पुराणस्य परमस्य च तत्त्वतः। होमासक्तो बुधो हौम्यं दद्यात् तत्फलसिद्धये।
नानाच्छिद्रनिरोधार्थं न्यूनताधिकतानयोः दोषयोः प्रशमार्थं च पठेन्नाम सहस्रकं तेन स्यात् सफलं सर्वं नास्त्यस्मादधिकं यतः 12 ब्राह्मणान् पश्चात् भोजयेन मधुपायसैः दद्यात् सुवर्णं धेनुं च व्रतपूर्णत्वहेतवे शक्तौ फलत्रयमितं स्वर्णसिंहं विधाय च तत्रास्य पुस्तकं स्थाप्यं लिखितं ललिताक्षरम् सम्पूज्यावाहनाद्यैः तदुपचारैः सदक्षिणं वस्त्रभूषणगन्धाद्यैः पूजिताय यथात्मने आचार्याय सुधीर दत्त्वा मुक्तः स्याद् भवबन्धनैः एवं कृते विधाने च सर्वपापनिवारणे फलदं स्यात् पुराणं तु श्रीमद्भागवतं शुभं धर्मकामार्थमोक्षाणां साधनं स्यान्न संशयः कुमारावुचुः इति ते कथितं सर्वं किं भूयः श्रोतुमिच्छसि श्रीमद्भागवतेनैव मुक्तिभुक्तिकरे स्थिते श्रुतोवाच इत्युक्त्वा ते महात्मानः प्रोचुर्भागवतीं कथां सर्वपापहरां पुण्यां भुक्तिमुक्तिप्रदायिनीं शृण्वतां सर्वभूतानां सप्ताहं नियतात्मनाम् यथा विद्धि ततो देवं तुष्टुः पुरुषोत्तमं तदन्ते ज्ञानवैराग्यभक्तीनां पुष्टता परा तारुण्यं परमं चाभूत सर्वभूतमनोहरं नारदस्य कृतार्थो भूतसिद्धे स्वीये मनोरथे पुलकीकृतसर्वाङ्गः परमानन्दसंभृतः एवं कथां समाकर्ण्यो नारदो भगवत्प्रियः प्रेमगदगदया वाचा तानुवाच कृताञ्जलिः नारदोवाच धन्योऽस्म्यनुगृहीतोऽस्मि भवद्भिः करुणापरैः अद्य मे भगवान् लब्धः सर्वपापहरो हरिः श्रवणं सर्वधर्मेभ्यो वरं मन्ये तपोधनाः वैकुण्ठस्थो यतः कृष्णः श्रवणाद्यस्य लभ्यते श्रुतोवाच एवं ब्रुवति वै तत्र नारदै वैष्णवोत्तमै परिभ्रमन् समायातः शुको योगेश्वरस्तदा तत्राययो षोडशवार्षिकस्तदा व्यासात्मजो ज्ञानमहाब्धिचन्द्रमाः कथावसाने निजलाभपूर्णः प्रेम्णा पठन् भागवतं शनैः शनैः दृष्ट्वा सदस्याः परमोरुतेजसं सद्यः समुत्थाय ददुर्महासनं प्रीत्या सुरर्षिस्तमपूजयत सुखं स्थितो वदत संशृणुतामलाङ्गिरं श्रीशुकोवाच निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मतशराणां शतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् श्रीमद्भागवतं पुराणतिलकं यद्वैष्णवानां धनं यस्मिन् पारमहंसमेवममलं ज्ञानं परं गीयते यत्र ज्ञानविरागभक्तिसहितं नैषकर्म्यमाविष्कृतं तत्शृण्वन् प्रपठन् विचारणपरो भक्त्या विमुच्येन्नरः स्वर्गे सत्ये च कैलासे वैकुण्ठे नास्त्ययं रसः अतः पिबन्तु सद्भाग्या मामुञ्चत कर्हिचितौ श्रुतोवाच एवं ब्रुवाणे सतिबादरायणौ मध्ये सभायां हरिराविरासीत् प्रहादबल्योद्धवफाल्गुनादिभिर्
वृत्तः शुरर्षिस्तमपूजयच्च तान् दृष्ट्वा प्रसन्नं महदाशने हरिं ते चक्रिरे कीर्तनमग्रतस्तदा भवो भवान्या कमलासनस्तु तत्रागमत कीर्तनदर्शनाय प्रहादस्तालधारी तरलगतितया चोद्धवः कांस्यधारी वीणाधारी सुरर्षिश्वरकुशलतया रागकर्तार्जुनोऽभू इन्द्रोवादीन मृदङ्गं जय जय शुकराः कीर्तने ते कुमारा यत्राग्रे भाववक्ता शरशरचनया व्यासपुत्रो बभूव ननर्तमध्ये त्रिकमेव तत्रौ भक्त्यादिकानां नटवत्सुतेजसाम् अलौकिकं कीर्तनमेतदीक्ष्य हरिः प्रसन्नोऽपि वचो ब्रवीत्ततौ मत्तो वरं भाववृतादवृणोध्वं प्रीतः कथा कीर्तनतोऽस्मि साम्प्रतं श्रुत्वैति तद्वाक्यमति प्रसन्नाः प्रेमार्द्रचित्ता हरिमुचिरे ते नगाः गाथासु च सर्वभक्तैरेभिस्त्वया भाव्यमिति प्रयत्नात् मनोरथोऽयं परिपूरणीयस्तथेति चोक्त्वान्तरधीयताच्युतः ततो नमत्तच्चरणेषु नारदस्तथा शुकादीनपि तापसांश्च अथ प्रहृष्टाः परिनष्टमोहाः सर्वे ययोः पीतकथामृतास्ते भक्तिः श्रुताभ्यां सह रक्षितास्था शास्त्रे स्वकीयैस्तदा शुकेन अतो हरिर्भागवतस्य सेवनात् चित्तं समायाति हि वैष्णवानां दारिद्र्यदुःखज्वरदाहितानां मायापिशाची परिमर्दितानां संसारसिन्धौ परिपातितानां क्षेमाय वै भागवतं प्रगर्जति शौनको उवाच शुकेनोक्तं कदा राज्ञे गोकर्णेन कदा पुनः शुरर्षये कदा ब्राह्मैष छिन्धि मे संशयं त्विमं सूतोवाच कृष्णनिर्गमात् 30 वर्षाधिकगते कलौ नवमीतो नभस्ये च कथारम्भं शुको करो परीक्षितश्रवणान्ते च कलो वर्षशतद्वये शुद्धे शुचौ नवम्यां च धेनुजो कथयत् कथाम् तस्मादपि कलौ प्राप्ते 30 वर्षगते सति ऊचुरूर्जेशिते पक्षे नवम्यां ब्रह्मणः सुताः इत्येतत्ते समाख्यातं यत् पृष्टोऽहं त्वया नघौ कलौ भागवती वार्ता भवरोगविनाशिनी कृष्णप्रियं सकलकल्मषनाशनं च मोक्त्यैकहेतुमिह भक्तिविलासकारी सन्तः कथानकमिदं पिबतादरेण लोके हि तीर्थपरिशीलनसेवया किं स्वपुरुषमपि वीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहर भगवत्कथासु मत्तान् प्रभुरहमन्यनृणां न वैष्णवानाम् असारे संसारे विषयविषसङ्गाकुलधियः क्षणार्धं क्षेमार्थं पिबत शुकगाथा तुलसुधां किमर्थं व्यर्थं भो व्रजत कुपथे कुतसितकथे परीक्षितसाक्षी यच्छ्रवणगत मुक्त्योक्तिकथने रसप्रवाहसंस्थेन श्रीशुकेनेरिता कथा कण्ठे सम्बध्यते येन स वैकुण्ठप्रभुर्भवेत् इति च परमगुह्यं सर्वसिद्धान्तसिद्धं सपदि निगदितं ते शास्त्रपुञ्जं विलोक्य जगति सुखकथातो निर्मलं नास्ति किञ्चित् पिब परसुखहेतोर्द्वादशस्कन्धसारम् एतां यो नियततया शृणोति भक्त्या यश्चैनां कथयति शुद्धवैष्णवाग्रे तौ सम्यग्विधिकरणात् फलं लभेते
याथार्थ्यान्न हि भुवने किमप्यसाध्यम्। ओम जय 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 श्री पद्मपुराणे उत्तरखण्डे श्रीमद्भागवत माहात्म्ये श्रवणविधिकथनं नाम षष्ठमः। ओम नारायणार्पणमस्तु।